हरि ओम श्री गुरुभ्यो नमः। श्री सीतालक्ष्मण भरत शत्रुघ्न हनुम समेत श्रीरामचंद्र स्वामिने नमो नमः। श्रीमद् वाल्मीकि रामायणं सुन्दरकाण्डं चतुश्चत्वारिंश सर्गः जम्बुमालिवधः। सन्दिष्टो राक्षसेन्द्रेण प्रहस्तस्य सुतो बली जम्बुमाली महादंसो निर्जगामधनुर्धरः रक्तमाल्यम्बरधरः सङ्गीरुचिरकुण्डलः महान् विवृत्तनयनश्च चण्ड समरुद्धुर्जयः दिग्धत्रिकूटप्रतिमो महाजलदसन्निभः महाभुजशिरस्कन्धो महादंशो महाननः महाजवो महोत्साहो महासक्तोर्विक्रमः आजगामधिवेगेन वज्राशनि निशमस्वनः धनु शक्रधनुप्रख्यं महद्रुचिरसायकं विस्फारयानो वेगेन वज्राश निशमस्वनं तस्य विस्फारघोषेण धनुषो महदादिशः परिशस्तनभश्चैव सहसा समभूर्यताम् उद्गच्छन्निव चादित्यः प्रभाभिरिवलोहितः लोहिताङ्गेन महदा कवचेनापि संवृतः तिष्ठ तिष्ठेति सहसा हनूमन्दमथाब्रवीत् रथेन खरयुक्तेन तमागतमुदीच्य सः हनुमान् वेगसम्पन्नो जहर्ष च ननादश तं तोरणविडङ्गस्तं हनुमन्तं महाकविं जम्बुमाली महाबाहुर्विव्याध निशितैशरैः अर्धसन्धेन वदने शिरस्येगेन कर्णिना बाहुर्विव्याधनाराशीर्दशभिस्तं कपीश्वरं तस्य तच्छुशुभे ताम्रं शरेणाभिहतं मुखं शरदीवाम्बुजं फुल्लं विद्धं भास्कररश्मिना तत्तस्य रक्तं रक्तेन रञ्जितं शुशुभे मुखं यथाकाशे महापद्मं सिक्तं चन्दनबिन्दुभिः चुकोपबाणाभिहतो राक्षसस्य महाकपिः ततः पार्श्वे अतिविपुलां ददश्च महतीं शिलां तरसां तां समुत्पाट्य चिक्केव बलवद्बली तां शरैर्दशभिः क्रुद्धः ताडयामास राक्षसः विपन्नं कर्म तद्दृष्ट्वा हनुमांश्चण्डविक्रमः सालं विपुलमुत्पाट्य भ्रामयामास वीर्यवान् भ्रामयन्तं कविं दृष्ट्वा सालवृक्षं महाबलं चिक्षेप स बहून् बाणान् जम्बुमाली महाबलः सालं चतुर्भिश्चिच्छेद वानरं पञ्चभिर्भुजे उरासेकेन बाणेन दशभिस्तो स्तनान्तरे सशरे पूरिततनुः क्रोधेन महदावृतः तमेव परिघं गृह्य भ्रामयामास वेगदः अधिवेगेन भ्रामयित्वा मरोत्कटः परिघं पादयामास जम्बुमालेर्महोरसी तस्य चैव शिरो नास्ति न बाहू न च जानुनी न धरुन् न रथो नाश्वा अस्तत्रादृशन्यनेशवः सहदस्तरसादेन जम्बुमाली महारथः पपात निहतो भूमौ चूर्णिदाङ्गविभूषणः जम्बुमालिं च निहतं किङ्करांश्च महाबलान् चुक्रोधरावणः श्रुत्वा कोपसंरक्तलोचनः सरोषसंवर्तिताम्रलोचनः प्रहस्तपुत्रे निहते महाबले अमात्यपुत्रानदिवीर्यविक्रमान् समाधिदेशासु निशाचरेश्वरः. ഇത് ശ്രീമദ് രാമായണേ സുന്ദരകാണ്ഡേ
चतुश्चत्वारिंश सर्गः। हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे। सर्वं श्रीकृष्णार्पणमस्तु।